षण्णवतितमः सर्गः। तथा तैकृत्तगात्रैस्तु दशग्रीवेण मार्गणैः बभूव वसुधा तत्र प्रकीर्णा हरिभिस्तदा रावणस्या प्रसह्यं तं शरसंपातमेकतः नश्येकु सहितुं दीप्तं पतंगाज्वलनं यथा तेर्दिता निशितैर्बाणैः क्रोशन्तो विप्रदुद्रुवुः पावकाश्ची समाविष्टा दह्यमाना यथा गजाः प्लवंगानामणिकाणि महाभ्राणीव मारुतः संयत्यौ समरे तस्मिन् विधमन् रावणशरैः कदनं तरसा कृत्वा राक्षसेन्द्रो वनौकसाम् आससाद ततो युद्धे त्वरितं राघवं रणे सुग्रीवस्तान् कपीन् दृष्ट्वा भग्नान् विद्रावितान् रणे गुल्मे सुषेणं निक्षिप्य चक्रे युद्धे द्रुतं मनः आत्मनसदृशं वीरं सतं निक्षिप्य वानरं सुग्रीवोऽभिमुखं शत्रुं प्रतस्थे पादपायुधः पार्श्वतः पृष्ठतश्चास्य सर्वे वानरयूथपाः अनुजग्मोर्महाशैलान् विविधांश्च वनस्पतीन् ननर्दयुधि सुग्रीवः स्वरेण महता महान् बोधयन् विविधांश्चान्यान् ममन्तोत्थमराक्षसान् ममर्द च महाकायो राक्षसान् बाणरेश्वरः युगान्तसमये वायुः प्रवृद्धानगमाणिव राक्षसानामणिकेषु शैलवर्षं बवर्षः अश्मवर्षं यथा मेघः पक्षीसङ्घेषु कानणे कपीराज विमुक्तैस्तैः शैलवर्षैस्तु राक्षसाः विकीर्णशिरसप्पेतोर्विकीर्णा इव पर्वताः अथ संक्षीयमाणेषु राक्षसेषु समन्ततः सुग्रीवेण प्रभग्नेषु नदत्सु च पतत्सु च विरूपाक्षः स्वखं नाम धन्वे विश्राव्य राक्षसः रथादाप्लुत् दुर्धर्षो गजस्कन्धमुपारुहत् सतं द्विपमथारुह्य विरूपाक्षो महाबलः ननर्धभीमनिर्ह्रादं वानरानभ्यधावत् सुग्रीवे स शरान् घोरान् विससर्ज चमुमुखे चमुमुखे स्थापयामास चोद्विग्नान् राक्षसान् संप्रहर्षयन् सोऽतिविद्ध शितैर्बाणैः कपीन्द्रस्तेन राक्षसा चक्रोश च महाक्रोधो अधे चास्य मनोदधे ततपादपमुद्धृत्य शूरसंप्रधनो हरिः अभिपत्य जघानास्य प्रमुखे तं महागजम्।
सत् प्रहाराभिहतः सुग्रीवेण महागजः अपासर्पद्धनु धनुर्मात्रं निशसाद ननाद च गजात्तु मथीतात्तूर्णम् अपक्रम्य स वीर्यवान् राक्षसोऽभिमुखशत्रुं प्रत्युद्गम्य ततः कपिम् आर्षभं चर्मखड्गं च प्रगृह्य लघुविक्रमः वत्सयन्निव सुग्रीवम् आससादव्यवस्थितम् स हि तस्याभिसङ्क्रुद्धः प्रगृह्य विपुलां शिलां विरूपाक्षस्य चिक्षेपः सुग्रीवो जलदोपमां सतां शिलामापतन्तीं दृष्ट्वा राक्षसपुङ्गवः अपक्रम्य सुविक्रान्तः खड्गेन प्राहरत् तदा तेन खड्ग प्रहारेण राक्षसा बलिना हतः मुहूर्तमभवत् भूमौ विसंज्ञ इव वानरः सहसा स तदोत्पत्य राक्षसस्य महावे मुष्टिं संवर्त्य वेगेन पातयामास वक्षसि मुष्टिप्रहाराभिहतो विरूपाक्षो निशाचरः तेन खड्गेन संक्रुद्धः सुग्रीवस्य चमो मुखे कवचं पातयामास पद्भ्यामभिहतोपतत् सत्समुत्थाय पतितः कपिस्तस्य व्यसर्जयत् तलप्रहारमशणेः समानं भीमनिस्वनं तलप्रहारं तद्रक्षः सुग्रीवेण समुद्यतं नैपुण्यान्मोचयित्वैनं मुष्टिनोरसीताडयत् ततस्तु संक्रुद्धतरः सुग्रीवो वानरेश्वरः मोक्षितं चात्मनो दृष्ट्वा प्रहारं तेन रक्षसा सद्ददर्शान्तरं तस्य विरूपाक्षस्य वानरः ततोऽन्यं पातयत् क्रोधाच्चङ्खदेशे महातलम् महेन्द्राशणीकल्पेण तलेनाभिहतक्षितौ पपातरुधिरक्लिन्नः शोणितं हि समुद्गिरन् श्रोतोभ्यस्तु विरूपाक्षो जलं प्रस्रवणादिव विवृत्तनयनं क्रोधात् सफेनं रुधिराप्लुतम् ददृशुस्ते विरूपाक्षं विरूपाक्षतरं कृतं स्फुरन्तं परिवर्तन्तं पार्श्वेन हृदिरोक्षितं करुणं च विनर्दन्तं ददृशुकपयोरिपुं तथा तु तौ संयति संप्रयुक्तौ तरस्विनौ वानरराक्षसानां बलार्णवौ सस्वनतुश्च भीमौ महार्णवौ द्वाविव भिन्नसेतु विनाशितं प्रेक्ष्य विरूपनेत्रं महाबलं तं हरिपार्थिवेन बलं समेतं कपिराक्षसानाम् उद्वृत्तगङ्गाप्रतिमं बभूव इत्याशे श्रीमद्रामायणे वाल्मीक्यादिकाव्ये युद्धकाण्डे षण्णवतितमः सर्गः